न्ताधारम् भुजन पद्मनाभं पद्मनाभम् सुरेशम् विश्वाधारम् गगन सदृशम् मेघवर्णम् शुभाङ्गम् लक्ष्मीकान्तम् कमल नयनम् योगि धृध्यान गम्यम् वन्दे विष्णुम् भव भयहरम् सर्वलोकैकनाथम् मेघश्यामम् प्रीतकंशेयवासं श्रीवत्साङ्कं कौस्तुभोद्भासिताङ्गम् पुण्योपेतम् पुण्डरीकाय दाक्षम् विष्णुं वन्दे सर्वलोकैकनाथम् नमः समस्त भूतानामादिभूताय भूभृते अनेकरूपरूपाय रूपाय रूपा विष्णवे प्रभ विष्णवे सशङ्खचक्रं सकिरीट कुण्डलं सपीत वस्त्रं सरसि रूपेक्षणम् सहार वक्ष शोभि कौस्तुभम् नमामि विष्णुम् शिरसा चतुर्भुजम् छायायाम् पारिजातस्य हेम सिंहासनोपरि आसीन